ನಮಸ್ಕಾರ ಎಲ್ರಿಗೂ. ಅತ್ಯಂತ ಶಕ್ತಿಶಾಲಿ ದಿನವಿದು. ನಾನು ಯಾಕೆ ಹೀಗೆ ಹೇಳಿದ್ದಂದ್ರೆ, ಇವತ್ತು ಸೋಮವಾರದ ದಿನ ಪ್ರದೋಷ ಬಂದಿದೆ. ಪ್ರದೋಷದ ದಿನ ಅಂದ್ರೆ ಶಿವದೇವರಿಗೆ ತುಂಬಾ ಇಷ್ಟ. ಅದ್ರಲ್ಲೂ ಸೋಮವಾರದ ದಿನ ಪ್ರದೋಷ ಬಂದ್ರೆ ಶಿವದೇವರಿಗೆ ಅಂತಹ ದಿನ ಇನ್ನೂ ಜಾಸ್ತಿ ಇಷ್ಟ. ಮತ್ತು ಈ ದಿನ ಶಿವದೇವರ ಹತ್ರ ಏನು ಕೇಳಿದ್ರೂ ಅದು ಸಿಗುತ್ತದೆ. ಪ್ರದೋಷದ ದಿನ ಶಿವದೇವರನ್ನು ಮತ್ತು ಮಹಾಲಕ್ಷ್ಮಿ ತಾಯಿಯನ್ನು ಆರಾಧಿಸಬೇಕು. ಹಾಗಾಗಿ ಇವತ್ತು ನಾನು ಶಿವದೇವರ ಮತ್ತು ಮಹಾಲಕ್ಷ್ಮಿ ತಾಯಿಯ ಸಂಯುಕ್ತ ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಜಪಿಸಿದ್ದೇನೆ. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ 108 ಬಾರಿ ಕೇಳಿದರೆ, ನಾನು ಮುಂಚೆ ಹೇಳಿದ ಹಾಗೆ ಶಿವದೇವರ ಹತ್ರ ಏನು ಕೇಳಿದ್ರೂ ಅದು ತುಂಬಾ ಬೇಗ ಸಿಗ್ತದೆ. ಪಾಪಕರ್ಮಗಳು ನಾಶವಾಗ್ತವೆ, ಮನಸ್ಸು ಶಾಂತವಾಗಿರ್ತದೆ, ಮನೆಯಲ್ಲಿರುವ ಸದಸ್ಯರಿಗೂ ಕೂಡ ಶುಭ ಫಲಗಳು ಸಿಗುತ್ತವೆ, ಸಂಕಷ್ಟಗಳಿಂದ ಮುಕ್ತಿ ಸಿಗ್ತದೆ, ಹಣಕಾಸಿನ ಸಮಸ್ಯೆ ದೂರವಾಗ್ತದೆ, ವ್ಯಾಪಾರದಲ್ಲಿ ಉತ್ತಮ ಧನ ಲಾಭವಾಗ್ತದೆ, ಶಾರೀರಿಕ ಹಾಗೂ ಮಾನಸಿಕ ಆರೋಗ್ಯ ಸುಧಾರಣೆಯಾಗ್ತದೆ ಮತ್ತು ಎಲ್ಲಾ ರೀತಿಯ ಸಮಸ್ಯೆಗಳು ದೂರವಾಗ್ತವೆ. ಇವತ್ತು ಪ್ರದೋಷ ಕಾಲ ಸಂಜೆ 5:34ರಿಂದ 8:11ರ ಮಧ್ಯದ ಸಮಯದಲ್ಲಿ ಇದೆ. ಮತ್ತು ಈ ಸಮಯದಲ್ಲಿ ಅಶ್ವತ್ಥ ವೃಕ್ಷದ ಕೆಳಗಡೆ ಒಂದು ದೀಪವನ್ನು ಹಚ್ಚಿ ಒಂಬತ್ತು ಪ್ರದಕ್ಷಿಣೆ ಹಾಕಿ ಬನ್ನಿ. ಸಾಧ್ಯವಾದ್ರೆ ಮನೆಗೆ ಬಂದ ನಂತರ ಶಿವದೇವರಿಗೆ ಮತ್ತು ಲಕ್ಷ್ಮಿ ತಾಯಿಗೆ ಎರಡು ದೀಪವನ್ನು ಹಚ್ಚಿ. ನಂತರ ಈ ಮಂತ್ರವನ್ನು ನಿಮಗೆ ಎಷ್ಟು ಬಾರಿ ಕೇಳಲಿಕ್ಕಾಗ್ತದೋ ಅಥವಾ ಜಪಿಸ್ಲಿಕ್ಕಾಗ್ತದೋ ಅಷ್ಟು ಬಾರಿ ಕೇಳಿ ಅಥವಾ ಜಪಿಸಿ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಸಾಲಿಗ್ರಾಮ ದೇವರು ಯಾವ ದೇವರ ರೂಪ ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಬಿ, ಶ್ರೀಕೃಷ್ಣ ದೇವರ ರೂಪ. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಶೋಭಾರಾಣಿ. ಶೋಭಾರಾಣಿಯವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡ್ಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡ್ವ. ಸೋಮವಾರ ಬರುವ ಪ್ರದೋಷದ ಹೆಸರೇನು? ಎ ಸೋಮ ಪ್ರದೋಷ, ಬಿ ಕುಜ ಪ್ರದೋಷ, ಸಿ ಬುಧ ಪ್ರದೋಷ, ಡಿ ಗುರು ಪ್ರದೋಷ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಸೋಮವಾರ ಪ್ರದೋಷ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳ್ವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಶ್ರೀ ಶಿವಾಯ ನಮಃ, ಓಂ ಶ್ರೀ ಮಹಾಲಕ್ಷ್ಮಿಯೇ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಆನ್ಲೈನಿಂದ ಗಂಟೆಯನ್ನು ಖರೀದಿಸಲು ಇಚ್ಛಿಸಿದರೆ ಈ ವಿಡಿಯೋದಲ್ಲಿ ಟ್ಯಾಗ್ ಮಾಡಿದ ಗಂಟೆಯನ್ನು ಖರೀದಿಸಬಹುದು. कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्द ಶ್ರೀ ಕೃಷ್ಣ ಜ್ಯೋತಿಷ್ಯಾಲಯ, ಉಡುಪಿಯ ಪ್ರಖ್ಯಾತ ಜ್ಯೋತಿಷ್ಯ ವಿದ್ವಾಂಸರು ದೈವಜ್ಞ ಶ್ರೀ ವಿದ್ಯಾತೀರ್ಥ ಪ್ರಸನ್ನ ಭಟ್. ನಿಮ್ಮ ಸಮಸ್ಯೆ ಯಾವುದೇ ಇದ್ದರೂ ತುಳುನಾಡಿನ ದೈವಾರಾಧನೆಯಿಂದ ಹಾಗೂ ಶ್ರೀಕೃಷ್ಣ ದೈವಿಕ ಶಕ್ತಿಯಿಂದ ಶಾಶ್ವತ ಪರಿಹಾರ ಮಾಡಿಕೊಡುತ್ತಾರೆ. यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्रीमहालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्रीमहालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्रीमहालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्रीमहालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः। सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्रीमहालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्रीमहालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्रीमहालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्रीमहालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्रीमहालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्रीमहालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्रीमहालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्रीमहालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्रीमहालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्रीमहालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्रीमहालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्रीमहालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्रीमहालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्रीमहालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्रीमहालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्रीमहालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्रीमहालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्रीमहालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्रीमहालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्रीमहालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्रीमहालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्रीमहालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्रीमहालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्रीमहालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्रीमहालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्रीमहालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्रीमहालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्रीमहालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्रीमहालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्रीमहालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्रीमहालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्रीमहालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः। सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः। यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम्। ॐ श्री महालक्ष्म्यै नमः।